सुमान्यः मङ्गलाचरणं कुर्मः। ॐ विश्वानि देव सवितर्तुरिदानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मन्यः। वयं तावत् अधुना कौमुद्याः उत्तरार्धे भागे विद्यमानं स्वरप्रकरणमादाय अस्याः कक्षायाः आरम्भं कुर्मः। तत्र यथा जानीमः एव वयं यत् तत्र मनीषीमहोदयायाः सम्पर्के सायिनव्यमहोदया पूर्वम् आसीत् अस्ति च, अपि च नव्यामहोदयायाः तत्र आग्रहानुसारं स्वरप्रकरणे विद्यमानानि कानिचन सूत्राणि अस्माभिः अत्र पठिष्यन्ते। एतत् मया अधुना समूहे स्थापितं यत् नव्यामहोदया पूर्वं प्रेषितवती। यथा धातुस्वराः, प्रातिपदिकस्वराः, प्रत्ययस्वराः, समासस्वराः, तिङन्तस्वराः, फिट्स्वराः इत्यादिरूपेण अत्र सूत्राणाम् उल्लेखः कृतः वर्तते। कस्यचित् विश्वविद्यालयस्य अथवा कस्याश्चित् संस्थायाः पाठ्यक्रमे निर्धारित अंशः एषः कश्चन वर्तते। अतः वयम् इदानीम् अत्र धातुस्वराः इत्येवं क्रमेण सूत्राणां पठनं करिष्यामः। स्वरविषये तत्र व्याकरणदृष्ट्या कीदृशं चिन्तनं तत्तत् शास्त्रे कदाचित् स्वरशब्दः अपि भिद्यते, नाम अर्थदृष्ट्या, रूपदृष्ट्या। यथा सङ्गीतशास्त्रे सारेगामपधनिसा इति सप्तस्वराः प्रसिद्धाः उच्यन्ते। तेषामपि यद्यपि तत्र उदात्तानुदात्तादिषु अन्तर्भावः भवति, परन्तु तत्र तेषां सप्तानाम् एकप्रकारेण पृथक्तया नामकरणं कृतं वर्तते। अत्र तु वयं वैदिके वाङ्मये अथवा लौकिकी वा संस्कृतभाषा, तत्र स्वरशब्देन नाम उदात्तः, अनुदात्तः, स्वरितः इति त्रयाणाम् उल्लेखं प्राप्नुमः। स्वरः नाम एते त्रयः स्वराः इति अवगच्छामः, जानीमो वा। स्वराणां भाषायां महत्त्वं भवति। कदाचित् स्वराः शब्दस्य अर्थस्फोरणे महत्त्वं भजन्ते, कदाचित् स्वरस्य परिवर्तनकारणात् अर्थपरिवर्तनमपि जायते, कदाचित् अर्थभेदः तावान् नापि भवति। शब्दस्य स्वस्य यः अर्थः, वर्णस्य वा स्वस्य यः अर्थः, तमेव अर्थम् आश्रयति सः स्वरः, कदाचित् भिन्नार्थमपि प्रकटयति। तो एतत् सर्वं ज्ञातुम् अस्माभिः स्वरविषयकं ज्ञानं तत्र प्राप्तव्यं भवति।
अस्तु। अग्रे अग्रे यथा यथं भवतां प्रश्नास्तत्र भविष्यन्ति, तथा वयं चर्चां करिष्यामः। सद्यः, हा, तत्र एषा या सूचिः प्रेषिता अस्ति खलु, अत्र धातु स्वरेषु धातोः इति सूत्रं, ततः अभ्यस्तानामादिः इति सूत्रम्, अनुदात्ते च इति सूत्रं, भ्रीः मद इत्यादि सूत्रं, लिति इति च सूत्रं वयं पठिष्यामः। आपो जुषाणो इत्यादि यत् सूत्रं वर्तते तत् सूत्रं तु स्वरसम्बद्धं नास्ति। तत् सूत्रं वैदिकप्रक्रियायां पृथक् अन्यत्र पठितं वर्तते। तत्रापि षष्ठाध्याये प्रकृतिभाव संबद्धम् इदं सूत्रं वर्तते। तत्रापि वैदिकः यः प्रकृतिभावः वर्तते, लौकिकः एकः भवति, वैदिकः एकः भवति। वैदिकः प्रकृतिभावः एतेन सूत्रेण क्रियते। अतः एतत् सूत्रं पश्चात् यदि अपेक्षा भविष्यति तर्हि पठिष्यामः। सद्यः वयं स्वरसम्बद्धानि इमानि सूत्राणि अत्र चर्चयिष्यामः, यत्र मुख्यतया धातुस्वरचर्चा वर्तते। धातुस्वराणां विशेषः अत्र अस्ति। तदनन्तरं प्रातिपदिकस्वराः यदा आगमिष्यन्ति तेषां चर्चा अग्रे अस्माभिः करिष्यते। तर्हि मान्याः, तत्र आयान्तु। तत्र इतः पूर्वं कौमुद्यां साधारणस्वरप्रकरणमेकं विभज्यते। भवन्तः इतः प्राक् पश्येयुरपि। इति साधारणस्वराः, नाम स्वराणां साधारण्येन तत्र काचित् चर्चा कृता भवति। तत्र अनुदात्तं पदमेकवर्जम् इत्यादयः नियमाः आरम्भात् उक्ताः वर्तन्ते। यथा तद्धितेषु कदाचित् भवन्तः दृष्टवन्तः स्युः, आदौ साधारणतद्धितप्रत्ययाः उच्यन्ते, येषाम् उत्सर्गतः सर्वत्रापि प्रवृत्तिः भवति, सर्वस्मिन्नपि तद्धितप्रकरणे। ततः विशेषेण अर्थशः अग्रे सूत्राणि उच्यन्ते, यथा अपत्याधिकारः, तस्य अपत्यं, पुनश्च रक्ताद्यर्थकप्रकरणम् इत्यादि इत्यादि रूपेण। एवम् इतः पूर्वं काचित् स्वरसम्बद्धा काचित् सामान्य व्यवस्था उक्ता वर्तते। अतः अस्य कृते साधारणस्वरः इत्युक्तम्। अत्रत्याः विषयाः यदि भवताम् अनुपस्थिताः स्युः तर्हि साधारणस्वरप्रकरणस्य विषयान् वयं अग्रे यथावश्यकतं द्रक्ष्यामः। सद्यः अस्तु, यथा भवताम् अपेक्षा अस्ति तदपेक्षानुगुणं वयं सूत्रस्य आरम्भमेव अत्र कुर्मः। तत्र प्रथमं सूत्रं भवति धातोः इति। अष्टाध्याय्यां धातोः इति सूत्रं स्थलद्वये श्रूयते। एकं तु तावत् तृतीयाध्यायस्य प्रथमे पादे, तत्र 90तमं वा 91तमं सूत्रम् अस्ति धातोः। तत्र धातोः विधीयन्ते ये प्रत्ययाः, ते प्रत्ययाः तत्र उक्ताः वर्तन्ते। अ, प्रकृते तु षष्ठाध्यायस्य धातोः इति सूत्रस्य प्रसङ्गः वर्तते। तत्रापि 62-शततममिदं सूत्रं धातोः इति। षष्ठ्यन्तं चेतत् सूत्रं वर्तते। तृतीयाध्यायस्थं यत् धातोः इति सूत्रं, तत्र तु पञ्चमी अस्ति, अत्र षष्ठी वर्तते। तद्व्याख्यानेन निर्णीयते। प्रकृते इतः पूर्वम् ऊनषष्ट्युत्तरशततमं सूत्रं भवति कर्षात् पतो घञून्त उदात्तः। कर्षात् पतो घञून्त उदात्तः इति सूत्रात् अन्तः अपि च उदात्तः इत्यनयोः द्वयोः तत्र अनुवर्तनं भवति। समीचीनम्। अनुवृत्तिं स्वीकृत्य ततः अर्थः उच्यते। शेषपूरणेन अर्थः उच्यमानः अस्ति अन्तः उदात्तः स्यात्। अन्तः इत्यत्र विसर्गस्य अश्रवणं शाकल्यलोपवशात् अस्ति। तर्हि शेषपूरणेन सूत्रार्थः उक्तश्चेत्
धातोः इति सूत्रेण सह सूत्रार्थः योजनीयः तावदेव समग्रः अपि सूत्रार्थः लब्धः भवति। धातोः अन्तः उदात्तः स्यात् इत्युच्यते। अन्तः नाम अन्तः यः स्वरः। यतः उदात्तानुदात्त स्वरिताः एते धर्माः स्वरधर्माः वर्तन्ते, अचां धर्माः वर्तन्ते। अतः अन्तः नाम अन्तिमः यः वर्तते। एकं तु अन्तर् इति शब्दः भवति, रेफान्तशब्दः, तत्तु अव्ययम् अस्ति। अन्तः बहिः एतस्य विपरीतार्थकः अन्तः तन्न अत्र अत्र तु अन्त इति शब्दः अकारान्तः अन्तिमत्ववाचकः अथवा अन्तिमवाचकः वर्तते। अतः धातोः यः अन्तः अस्ति सः उदात्तः भवति। अन्तः कः? अन्तः इति चेत् कश्चन अज एव, नाम उदात्तः यः धर्मः वर्तते सः धर्मः तत्र अ, अचः एव वर्तते। कुतः? यतोहि तत्र एतदस्ति खलु अस्माकम् उच्चैरुदात्तः नीचैरनुदात्तः। तत्र ताल्वादिषु सभागेषु स्थानेषु ऊर्ध्वभागे निष्पन्नः अच् उदात्तः स्यात्, अधोभागे निष्पन्नः अच् अनुदात्तः स्यात्। समाहारस्वरितः नाम उदात्तानुदात्तत्वे वर्णधर्मौ समाह्रियेते यस्मिन् सः अच् स्वरितः, तत्र अच् इति अनुवृत्त्या लभ्यते प्रथमाध्याये। अतः उदात्तः अनुदात्तः स्वरितः एष धर्मः अच एव अस्ति, अचः एव अस्ति इति कारणतः एतस्य सूत्रस्य अर्थपूर्तिः अस्माभिः अचः इति पदस्य निवेशेन अत्र करणीया। अतः धातोः यः अन्तः वर्तते, अन्तः अच् वर्तते, अन्तिमः अच् यः वर्तते सः उदात्तः भवति इति सूत्रस्य अर्थो भवति। समीचीनं। तर्हि उदाहरणं पश्येम। एष तु अर्थः। उदाहरणद्वयं प्रकृते प्रदत्तं वर्तते। तत्र उदाहरणद्वये प्रथमम् उदाहरणं यद् वर्तते तत् गोपायतन्नः इत्यस्ति। सम्यक्। कस्यचन वेदस्य वेदमन्त्रस्य अंशः तत्र इदं पदं प्रयुक्तं वर्तते, गोपायतन्नः। गोपायतन् इति प्रकृते आम्, लोटि एतद् भवति। लोटि अपि मध्यमपुरुषस्य तत्र द्विवचनान्तम् इदं भवति। लोटि मध्यमपुरुषस्य द्विवचने थस् भवति, थसः स्थाने तमादेशं विधाय गोपायतम् इति रूपं सिद्धं भवति। तथापि अत्र मूलतः अस्माभिः गच्छद्भिः भाव्यम्, अपि च धातोः इति सूत्रस्य प्रवृत्तिः करणीया। प्रकृते च यत् चिह्नत्रयं दृश्यमानं वर्तते, एतत् पश्यन्तु। अत्र एकं चिह्नम् अस्ति, अत्र एकं चिह्नं वर्तते, उपरि एकं चिह्नं वर्तते। एतद् वैदिकं चिह्नं भवति। अधः या रेखा इत्थं दृश्यते सा अनुदात्त नामा काचित् रेखा भवति, नाम अनुदात्तपदेन व्यवह्रियते। उपरि एवं रीत्या या अत्र उपरि एवं रेखा दृश्यमाना वर्तते, एषा स्वरितत्वज्ञापिका रेखा भवति। स्वरितचिह्नम् एतेन बोध्यते। यत्र कापि रेखा एव न भवति, यथा य इत्यत्र या कापि यत्किमपि चिह्नं नास्ति, न उपरि अस्ति न अधः अस्ति, तादृशः सः स्वरः उदात्तः भवति इति तत्र यदि चिह्नविवेकः अपि अस्ति, चिह्नज्ञानमपि अस्ति, तर्हि इतोपि स्वराणाम् अवगमने अस्माकं सौकर्यं स्यात् इत्यस्ति। अस्तु। तर्हि गोपायतन् कथमयं प्रयोगः सिद्ध्यति चेत् अत्र मूलतः पश्येम यदि, तर्हि गुपू इति धातुः भवति। ऊदितयः अस्ति गुपू रक्षणे, तस्य ऊकारस्य इति संज्ञया तत्र नाम लोपः भवति, गुप् इति अवशिष्यते। ततः गुप् इति यः धातुः वर्तते, तस्मिन् धातौ एक एव अच् वर्तते, गुप्। एवं रीत्या एकः एव अच् अत्र वर्तते, गुप् इति। तर्हि अ, धातोः किं वदति? धातोः अन्तः उदात्तः स्यात्, नाम अन्तिमः अच्। अत्र तु प्रकृते गुप् इति धातुं यदि पश्यामः,
अस्मिन् एकः एव अच् अस्ति, गकारोत्तरवर्ती उकारः च सः अस्ति। अतः तत्र अ, सः कथम् अन्तिमः स्यात् इति चेत् व्यपदेशिवद्भावेन भवति। व्यपदेशिवद्भावः भवति श्रुत एव स्यात्। यथा लोके कञ्चन जनकं यदि पृच्छति भवतः कति पुत्राः, तर्हि सः वदति अयमेव मम प्रथमः, अयमेव मध्यमः, अयमेव अन्तिमः। नाम एकस्मिन्नेव आदित्वस्यापि अन्त्यस्यापि मध्यत्वस्यापि अध्यारोपं सः करोति। तादृशः अध्यारोपः अतिदेशः भवति। अतः अत्र विद्यमानः यः उकारः वर्तते, सः उकारः अपि तत्र अन्त्यः, अन्तिमः, अन्तः वा अस्ति इति चिन्तनीयम्। अतः अतः अस्य धातोः इत्यनेन उदात्तता भवति। एषः उकारः उदात्तः भवति। भवतु नाम ततः परं प्रकृते अत्र भवद्भिः तत्र भ्वादिगणे भ्वादिगणीया प्रक्रिया यदि पठिता स्यात्, तर्हि तत्र केचन धातवः सन्ति। गुपु धूप विच्छिपणि पनिभ्यः धातुभ्यः तत्र स्वार्थे आय प्रत्ययः भवति इति भवद्भिः तत्र पठितं स्यात्। तर्हि गुप् धातोः आय इति प्रत्ययः भवति। गुप् आय इति जायते। ततः प्रकृते पुगन्तलघुपदस्य चैत्यनेन गुणः भवति। गोप आय गोपाय इति जायते। किञ्च गोपाय इति आय एषः यः प्रत्ययः, सः प्रत्ययः सनादिषु अन्यतमः। अतः कारणात् सनाद्यन्ता धातवः इत्यनेन सूत्रेण तत्र धातुसंज्ञा गोपाय एतस्यापि भवति। अत्र एकम् अवधेयं यत् नाम अस्माकं धातोः इति अधिकारे ये धातुस्वराः उक्ताः वर्तन्ते, अपि च धातोः इति इत्यनेन सूत्रेण केवलस्य शुद्धस्य एव धातोः अन्तः उदात्तः भवति इति न। नाम उपदेशावस्थायां धातुपाठे ये धातवः पठिताः तेषामेव उदात्तता भवति इति न। परन्तु तत्र णिजन्ताः धातवः स्वार्थप्रत्ययान्ताः धातवः सन्नन्ताः वा अथवा अ, तत्र सनादिषु यथा अधुना आय इति प्रत्ययः उपस्थितः अस्ति, तादृश आयान्तो वा धातुः, तादृशः धातवः सर्वेपि अत्र गृह्यन्ते। अतः अधुना अस्माकं पुरतः यः तत्र गोपाय इति धातुः लब्धः वर्तते, तत् तस्य धातोः अपि नाम गोपाय इति सनाद्यन्तः यः धातुः अस्ति, तस्मिन् धातौ अपि यः अन्तः अकारः अथवा अन्तिमः यः अकारः अस्ति, यकारात् परतः यः अकारः अस्ति, तस्य अकारस्य अपि धातोः इत्यनेन सूत्रेण उदात्तता जायते। नाम एषः गोपाय, अत्र पश्यन्तु, गोपाय इत्यत्र विद्यमानः यः यकारोत्तरवर्ती अकारः अस्ति, सः अधुना उदात्तः जातः। अतः एषः धातुः अधुना अन्तोदात्तः अस्माकं सविधे उपलब्धः वर्तते। समीचीनं। ततः परं पूर्वम् एकः नियमः पठितः वर्तते, अनुदात्तं पदमेकवर्जम् इति। हम्म? नाम तत्र अस्माकं अ, तत्र अ, यत्र कस्मिंश्चित् पदे कस्मिंश्चित् शब्दे वा यः स्वरः उदात्तः भवति, तमेकम् उदात्तं विहाय अन्ये ये स्वराः दृश्यन्ते, ते स्वराः अनुदात्ताः सम्पद्यन्ते इति अनुदात्तं पदमेकवर्जम् इत्यनेन उच्यते। अतः इदानीम् अत्र किं जायते नाम एषा प्रक्रिया शेषनिघातः इत्यपि उच्यते। नाम अत्र अन्तोदात्तता लब्धा। नाम यकारोत्तरवर्ती अकारः यः अस्ति, सः अधुना अत्र उदात्तः सम्पन्नः। उदात्तसम्पन्नः चेत् अनुदात्तं पदमेकवर्जम् इत्यनेन अन्यौ यौ द्वौ स्वरौ स्तः, गकारोत्तरवर्ती ओकारः अपि च तत्र विद्यमानः पकारोत्तरवर्ती आकारः, अनयोः अनुदात्तता भवति। समीचीनम्। अतः
एतेन सूत्रेण वस्तुतः यत् कार्यं करणीयं केन धातोः इत्यनेन सूत्रेण तत्तु कार्यम् अत्र सम्पन्नं वर्तते। नाम गोपाय इति सनादिः धातुः। आम्, यदा सनाद्यन्तः एषः धातुः नास्ति, केवलं मूलतः गुप् इति धातुः वर्तते, तत्र तु उकारस्य उदात्तता भवति। परन्तु गुपधातोः स्वार्थेऽपि प्रत्ययः उक्तः अस्ति खलु, आय इति प्रत्ययः। अतः आय इति प्रत्ययं स्वीकृत्य यदा एषः धातुः आयान्तः नाम सनाद्यन्तः सम्पद्यते, तदा अस्य पुनः धातुसंज्ञा भवति। अतः पुनः यदा स्वार्थप्रत्ययान्ततया गोपाय इति धातुत्वं गृह्णाति, ततः तु इदानीं गूप इति न, परन्तु गोपाय इति समग्रः एव अत्र धातुः स्वीक्रियते। तर्हि अत्र अन्ते विद्यमानः यः यकारोत्तरवर्ती अकारः, सः धातुः इत्यनेन सूत्रेण उदात्तः भवति। अन्यद् यत् स्वरद्वयं वर्तते तत्तु अत्र अनुदात्ततां भजते सम्यक्। अतः अस्य तु कार्यम् एतावदेव अत्र अस्ति। परन्तु इतः अग्रे नाम अत्र गोपायतं यत् समग्रं दृश्यमानं वर्तते, अत्र स्वरितः कथम् आगतः, तत्रापि अन्या काचित् प्रक्रिया वर्तते। ततः वयं गोपाय इति यदा लब्धं भवति, ततः परं वयं किं कुर्मः, लोटम् आनयामः। लोट् च इत्यनेन मध्यमपुरुषस्य द्विवचनस्य विवक्षायां थस् इति प्रत्ययः आयाति, तस्य स्थाने थस्थस्थमिपान्तान्तन्तामः इत्यनेन तमादेशः भवति, शप् इति विकरणप्रत्ययः आयाति, पररूपादिकं भूत्वा गोपायतम् इति रूपं सिद्धं भवति। ततः किं भवति मान्याः, तत्र आम्, यः हम्म, तत्र तम् इत्यत्र तकारोत्तरवर्ती यः अकारः अस्ति खलु, तम् इत्यत्र तकारोत्तरवर्ती यः अकारः अस्ति, तस्य अनुदात्तता विधीयते। तदर्थमपि एकं सूत्रं वर्तते, तत् सूत्रम् अग्रे आगमिष्यति। तास्य अनुदात्तेङ्गिदुपदेशाल्लसारवधातुकमनुदात्तमन्निवङोः इति दीर्घं सूत्रं वर्तते। तेन तकारोत्तरवर्तिनः अकारस्य प्रकृते अनुदात्तता भवति। ततः अस्य अनुदात्तस्य नाम तकारोत्तरवर्ती अकारः यः अनुदात्तः सम्पन्नः, तस्य उदात्तादनुदात्तस्य स्वरितः इत्यनेन सूत्रेण स्वरितविधानं भवति। उदात्तादनुदात्तस्य स्वरितः इति किं कथयति, उदात्तात् नाम यकारोत्तरवर्ती अकारः उदात्तः अस्ति खलु, धातोः इत्यनेन सूत्रेण सः उदात्तः विहितः, तस्मात् परतः यः अनुदात्तः भवति, तम् इति तास्यनुदात्तङ्गित इत्यादि सूत्रेण अनुदात्तः कृतः आसीत् खलु, सः स्वरितत्वेन अत्र परिवर्तितः भवति। अतः उपरि एवं चिह्नं तत्र आनीय स्थाप्यते। अतः अत्र मुख्यं कार्यं तु तावदेव, यकारोत्तरवर्तिनः अकारस्य उदात्तत्वविधानं, तस्य उदात्तत्वविधानात् परं सम्बद्धानि अन्यानि अपि सूत्राणि अत्र युक्तानि भवन्ति। यथा अनुदात्तं पदमेकवर्जं येन गोपा इत्यत्र विद्यमानौ स्वरौ अनुदात्तौ क्रियेते, पुनश्च तम् इत्यत्र विद्यमानः तकारोत्तरवर्ती अकारः अपि अनुदात्तः भवति, पश्चात् उदात्तात् अनुदात्तस्य स्वरितः इत्यनेन तस्यापि स्वरितता भवति इति अस्ति विषयः। पश्यन्तु, यथा वयं स्वरभिन्ने प्रकरणे अथवा वैदिकप्रक्रिया भिन्ने प्रकरणे व्याकरणपठनसमये एकां बुद्धिं कुर्मः सामान्यतया। कां बुद्धिं कुर्मः, यत् प्रयुक्तानां खलु इदमन्वाख्यानं, नाम एतद् व्याकरणशास्त्रं ये प्रयोगाः कृताः सन्ति वाङ्मये, तेषाम् अन्वाख्यानं करोति। शब्दानां निर्माता निर्मातृ नास्ति व्याकरणं, नाम शब्दानां निर्माणं करोति, भाषां सृजति। भाषा भा, भाषायां विद्यमानाः ये शब्दाः सन्ति, तेषां शब्दानां निर्माणं व्याकरणं करोति इति नास्ति, सुतरां नास्ति। परन्तु ये अनादिकालात् यः शब्दः वर्तते वेदरूपेण, यः परम्परया लब्धः वर्तते, तस्य अन्वाख्यानं करोति, तस्य व्याकृतिं करोति, व्युत्पत्तिं करोति, तस्य व्युत्पत्त्यादिना अर्थं बोधयति। तद्वदेव तत्र अस्माकं लौकिकानां वा वैदिकानां वा शब्दानां या स्वरव्यवस्था अस्ति, तत् स्वरव्यवस्थाविषये अपि चिन्तनीयम्। अस्माकं पूर्वं ये वैदिकाः प्रयोगाः सन्ति, तेषु वैदिकेषु प्रयोगेषु तत्र ऋषिभिः अथवा श्रुतिपरम्परया
अस्माकं कृते यः उपदेशः लब्धः, तस्मिन् उपदेशे तत्र यः यः स्वरः श्रुतिपरम्परया यथारूपेण तत्र उच्चारितः अथवा लब्धः, यदा गो इत्यत्र विद्यमानः ओकारः अनुदात्तः परम्परया लब्धः अस्ति, पा इत्यत्र आकारः अनुदात्तः परम्परया लब्धः अस्ति, तम् इत्यत्र पुनः स्वरितः लब्धः वर्तते, उदात्तस्तु अत्र एक एव लब्धः वर्तते य इति। अतः तस्य नाम उच्चारणविषये परम्परया यथा स्वरोच्चारणं यथा लब्धम् अथवा स्वराणां यथा स्थितिः परम्परया शब्देषु लब्धा, सूत्रकारेण तस्य केवलम् अन्वाख्यानमेव कृतं वर्तते। यथा अन्येषां शब्दानां सः अन्वाख्यानं करोति, तद्वद् स्वराणामपि अन्वाख्यानं करोति। अतः यथा वयं वदामः खलु, तत्र उत्तरभारते तावत् माध्यन्दिनशाखायां शुक्लयजुर्वेदस्य एते स्वराः हस्तेन प्रदर्श्यन्ते, नाम हस्तचिह्नं तत्र भवति, हस्तेन उदात्तानुदात्तत्वस्य स्थितिः प्रकटय्य प्रदर्श्यते। दक्षिणभारते तावत् तैत्तरीयशाखाध्यायिनः कृष्णयजुर्वेदे वेदिनः तावत् ते मुखेनैव स्पष्टं स्फुटम् उच्चारयन्ति एतत् स्वरम् इति। अत्रापि मुखेन उच्चार्यते, परन्तु मुखोच्चारणपूर्वकं हस्तेनापि एते स्वराः प्रदर्श्यन्ते। एतत् सर्वमपि भाषायाः वैशिष्ट्यं ज्ञापयति। तदेव मनसि स्थापनीयं। क्वचित् एते स्वराः अर्थं परिवर्तयन्ति समासादिषु, क्वचित् अर्थं न परिवर्तयन्ति, परन्तु सः सः स्वरः तत्र तत्र उदात्तो वा भवतु अनुदात्तो वा भवतु इति परम्परया यः शब्दराशिः लब्धः वर्तते, तत्र स्वरव्यवस्थार्थम् एतानि सूत्राणि विरचितानि वर्तन्ते सूत्रकारेण। तर्हि वदन्तु मान्याः, अपि च एवमेव एतादृशम् अत्र तु एकम् उदाहरणं दत्तं, वयम् एकम् उदाहरणम् इतोपि अत्र अग्रे द्रक्ष्यामः। असि सत्यः इति अत्र पश्यन्तु, एतदपि द्रक्ष्यामः। असि सत्यः, तर्हि असि इत्यत्र अस् धातुमादाय अत्रापि चर्चा भविष्यति, परन्तु एवमेव अत्र अन्यानि अपि उदाहरणानि भवितुम् अर्हन्ति। यत् धातोः इति तु एकं निदर्शनं प्रदत्तं वर्तते, एवमेव अन्यानि अपि यदि तत्र धातु द्वारा निष्पन्नानि पदानि सन्ति, तत्रापि एवं स्वरव्यवस्था अस्माभिः ज्ञातव्या भवति इति अस्ति अत्र विशेषः। अवगम्यते वा मान्याः? आं महोदय, अवगतं। सर्वमपि अवगतम्। सम्यक्। वंशीजी भवत्याः महोदय, तत्र धातोः निर्माणात् अनन्तरमेव स्वरव्यवस्था भवति किल? सनाद्यन्तधातवः तत्र कोपाय इति भवति, तस्मात् अनन्तरं स्वरनिर्माणं सूचनं किं स्वरप्रक्रिया आरभ्यते, तदेव तस्मात् एव किल? यत्र सनादीनां प्रसङ्गः हा हा, नो यदि चेत् नास्ति, तत्र पठति नो भवति इत्यादिषु यदि सनादीनां चर्चा नास्ति, तर्हि तु तत् यथा पठ धातुः अस्ति, धातोः इत्यनेन तर्हि पकारोत्तरवर्तिनः आकारस्य एव तत्र स्वरितत्वविधानं क्रियते तावदेव। हा, फट् इत्यस्य पकारस्य उत्तरवर्ति अकारस्य तत्र उदात्तता। उदात्तता भवति, तस्मात् ठकार उत्तरवर्ति अकारस्य स्वरितः भवति, तदेव किल महोदय? तदेव नाम अनुदात्तं पदमेकवर्जम् इत्यनेन शैक्षणिकः भवति। सत्यं सत्यं। अवशिष्टाः सर्वेपि स्वराः अनुदात्ताः भवन्ति, पुनः उदात्ताद् अनुदात्तस्य स्वरितः, नाम उदात्तात् परतः यत्र कुत्रापि अनुदात्तः लभ्यते तस्य स्वरितविधानं भवति। अतः अस्तु पठति अस्तु। इत्यत्र ठकारोत्तरवर्ती अकारः स्वरितः भवेत् इति अस्ति। आम् आं, सत्यं, समीचीनं महोदय, अवगतम्। एवमस्ति। सम्यक्। तर्हि अन्यद् उदाहरणं पश्यामः। असि सत्यः इति। हे ईश्वर अथवा हे परमात्मन्, त्वमसि सत्यः इति किमपि वेदे वाक्यांशः एषः। अतः प्रकृते कः धातुः इति चेत् असि, अस् भुवि इति प्रसिद्धः धातुः अस्ति। भूधातोः यः अर्थः, तस्मिन् अर्थे एषः धातुः भवति। तर्हि प्रकृते तदेव अस् धातोः यः अकारः अस्ति, तस्य धातोः इत्यनेन सूत्रेण अन्तोदात्तता भवति।
नाम एषः अकारः व्यपदेशीवद्भावेन धातोः अन्त्यः अपि एषः एव, अतः अस्य एषः उदात्तः भवति, तत् सिप् प्रत्ययः भवति। सिपः सि इति अवशिष्यते, एषः पित् अस्ति। पित् अस्ति इति कारणात् पूर्वमेकं सूत्रं पठितमस्ति, अनुदात्तौ सुप्पितौ, तृतीयाध्यायारम्भे एव अस्ति खलु, प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ इति। अतः एतेन एषः सिप् अनुदात्तः भवति। तर्हि सः एव नियमः पुनः आगत्य अत्र तिष्ठति, कः? उदात्तादनुदात्तस्य स्वरितः, उदात्तात् परतः यः अनुदात्तः सः अनुदात्तः स्वरितः भवति। अतः एव अत्र पश्यन्तु, एतत् स्वरितचिह्नम् एवं दृश्यमानं वर्तते। अतः एवम् अत्रापि व्यवस्था ज्ञातव्या। अतः असि इति अस्ति। अ, कदाचित् एतादृशम् अन्यद् उदाहरणं स्वीकुर्वन्तु, जहि, हम्म, अथवा कुरु। तर्हि तादृशेषु धातोः इति अप्लै करणि, अपि च तदेव अ, अनुदात्तौ सुप्पितौ, अथवा यथा यथम्, अपि च उदात्तादनुदात्तस्य स्वरितः, एवम् एतदपि अत्र उदाहरणं भवति। तर्हि वाङ्मये अ इति, असि इत्यस्य अ इति उदात्तत्वेन उच्चार्यते, सि इत्यत्र विद्यमानः इकारः अनुदात्तत्वेन स्वरितत्वेन उच्चार्यते इति विषयः। स्वरितः च कः उदात्तान्, तत्र समाहारः स्वरित इति च वयं जानीमः। सम्यक् मान्यः? स्पष्टम्? आम् आम् आं महोदय। महोदय। एतत् सूत्रं तु भवत्या न निर्दिष्टं खलु, नव्या महोदय? आं महोदय, एतत् तत्र न आ, दत्तमस्ति। तर्हि वयम् अग्रिमं सूत्रं पठामः। आं महोदय। तर्हि कदा यावत् एषा कक्षा करणीया वस्तुतः महोदय? तस्याः परीक्षा अस्ति न न न, तन्न तन्न, कक्षा समयः प्रतिदिनं, हा, प्रतिदिनं तु दिनत्रयं। दशवादनं यावत्, परन्तु पश्यतु, तस्याः परीक्षा अस्ति महोदय। कदा अस्ति? परीक्षा तु अग्रे अस्ति खलु, कदा उक्तम् इति महोदय? तत्र 10 दिनाङ्कात्, एप्रिल् मासस्य 10 दिनाङ्कात् परीक्षाणाम् आरम्भः अस्ति। अ, परन्तु तस्य एक्साक्ट् डेट् अधुनापि तत्र रिलीस् न कृतमस्ति, यतः ते सप्ताहात् प्राक् अपि रिलीस् कुर्वन्ति हाल् टिकेट् तेन एप्रिल् सह। एप्रिल् दशमदिनाङ्कात् खलु? आम् आम्। अस्तु अस्तु। तर्हि अद्य भवतु अल्पारम्भः क्षेमकरः इति न्यायेन। आम् आम्, सत्यम्। श्वः तर्हि आं पश्यामः, महोदय। श्वः पश्यामः। अस्तु अधिकाधिकं अस्तु महोदय। सपाददशवादनं यावत् पाठयितुं शक्नुयाम्। ततः परं तु कदाचित् यदि आम् आम् अधिकम् इष्यते तर्हि वयं सार्धनववादनापेक्षया सपादनववादने वा नववादने वा कुर्याम। तर्हि रात्रौ तर्हि शयनाय विलम्बः न स्यात् इति आम् कारणात् आम्, क्षम्यतां महोदय। अस्तु दशवादनम् अधिकाधिकं सपाददशवादनं यावत् तु करिष्यामः। अस्तु, तर्हि अद्य भवतु। भवन्तः किञ्चित् चिन्तनं कृत्वा यान्तु, श्वः वयम् अग्रे पश्यामः। तर्हि मङ्गलं कुर्मः। तर्हि श्रौत्रार्हन्ति जनैर्महर्षिधरः पिबन् ओष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे पूर्वार्थेऽरतिथितास्तुर्यपञ्चमाध्यायमूर्तिनः कथितास्तुर्यपञ्चमाध्यायः प्रत्यया अथ कथ्यन्ते प्रातिपद्यते तृतीयाध्याये तृतीयाध्याये। गोचराः। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः सिद्धविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च तत्र धातुस्वरप्रकरणस्य अस्य प्रथमः एषः पाठः अस्माकं क्रमे मङ्गलभूतः एव इति अवगन्तव्यं, सम्पन्नः अभूत्। महोदय, एकं प्रश्नं प्रष्टुं शक्नोमि वा? आं वदतु। तत्र किं नाम, यथा तत्र कौमुद्यां तत्र उदाहरणद्वयं प्रदत्तम् अस्ति, परन्तु एतद् विहाय लघुरूपेण भवद्भिः कानिचन उदाहरणानि दातुं शक्यन्ते वा? यतः मम अभ्यासः भवति, नाम हा, तत्र धातोः उपयोगं कर्तुं तत्र कानिचन लघुभूतानि उदाहरणानि केवलं तत्र 5 वा 6 वा दातुं शक्यते वा भवद्भिः? आं, यथा असि इति क्रियापदमस्ति खलु, लोट्लकारस्य आमाम् मध्यमपुरुषस्य आम् एकवचनमस्ति। आमाम्। तर्हि एवमेव यथा यत्र सि सि आगच्छति तादृशमेकं स्वीकर्तुं शक्नुमः। अस्तु। यथा पठसि, हा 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 हा। लिखसि, अस्तु क्रीडसि,
अस्तु तत्र अस्तु किमपि न, महोदय। पठसि इत्यत्र भवती जानाति पठ धातुः अस्ति। एवमेव पठति इत्यत्रापि तत्र अहं कृतवती नाम सर्वेषु अपि रूपेषु। पठति इत्यत्रापि सम्भवति, नास्ति क्लेशः। लिखामि आ, इत्यत्रापि सम्भवति। लिखामि इत्यत्र लिख् धातुः अस्ति, लकारोत्तरवर्तीयः इकारः सः धातोः इत्यनेन उदात्तः, समाप्तः विषयः। अपठिषम् इत्यादिषु अपि तत्र कर्तुं शक्यते वा अथवा तत्र हा, भेदः भवति? अपठिष्यम् इत्यत्रापि पठधातोः तु तत्र धातुः तु तत्रापि अस्ति, अत्र अतः पकारोत्तरवर्तीयः अकारः सः तत्र उदात्तः भवति आमाम् आं महोदय, अवगतम् अवगतम्। इति अस्ति। अस्तु महोदय, धन्यवादः महोदय। अस्तु अस्तु अस्तु, तर्हि धन्यवादः महोदय। मिलामः। नमो शुभरात्रि। धन्यवादः महोदय।